विवाह मम पुनर्मन्दभागिन्याः दृश्यमानमपि सर्वमेतत्। सखि वासन्ती, अत्र उपविश। महाराजा, अपि कुशलं कुमार लक्ष्मणस्य? अहो महाराज इति निष्प्रणयम् आमन्त्रणपदम्, अन्यच्च लक्ष्मणस्य केवलं कुशलं पृच्छ्यते। मन्ये सीता परित्यागवृत्तान्तः अनया विदितः इति। आम्, कुशलं कुमार लक्ष्मणस्य। अयि देव, कीदृशः कठोरः भवान्? सखि वासन्ती, किमिति एवं वदसि? पूजार्हः खलु आर्यपुत्रः। त्वं जीवितं, त्वमसि मे हृदयं द्वितीयं। त्वं कौमुदी नयनयोः अमृतं त्वमङ्गे इत्यादिभिः प्रियशतैः अनुबध्य मुग्धां तामेव। शान्तम्, अथवा किमिहोत्तरेण किमिहोत्तरेण। स्थाने वाक्यनिवृत्तिः मोहश्च। सखी, समाश्वसिः समाश्वसिः। सखी वासन्ती, देव, तत्किमिदम् अकार्यम् अनुष्ठितं देवेन? सखि वासन्ती, विरम विरम। लोको न मृष्यते इति। तत् कस्य हेतोः? स एव जानाति किमपि। अयि कठोर, यशः किल ते प्रियम्? किमयशो ननु घोरम् अतः परम्? किमभवद् विपिने हरिणीदृशः? कथय नाथ, कथं बत मन्यसे? वासन्ती, त्वमेव दारुणा कठोरा च, या प्रदीप्तमपि आर्यपुत्रस्य हृदयं पुनः प्रदीपयसि। का अन्या भवेत्? चकितहरिणीलोचनायाः गर्भभरालसायाः तस्याः मृदुमृणालसदृशं शरीरं क्रूरमृगैः भक्षितं स्यात्। आर्यपुत्र, न तथा, एषाहं जीवामि। हा प्रिये जानकी, क्वासि? हाधिक, आर्यपुत्रोऽपि मुक्तकण्ठं रोदिति। वत्से, साम्प्रतमेतत् कर्तव्यानि खलु दुःखितैः दुःखनिर्धारणानि। पूरोत्पीडे तटाकस्य परिवाहः प्रतिक्रिया। शोकक्षोभे च हृदयं प्रलापैरैव धार्यते। हा कष्टम्, हा कष्टम्। दुःखेन हृदयं दलति, किन्तु द्विधा न भिद्यते। मूर्छा भवति, परन्तु चेतना नापगच्छति। अन्तर्दाहः शरीरं ज्वलयति, किन्तु न भस्मीकरोति। विधिः पुनः पुनः मर्मसु प्रहरति, जीवितं नापहरति। ममापि स एव स्थितिः। हे पौराः, जानपदाः, प्रजाजनाः, सीतायाः मम गृहे वासः भवद्भिः नेष्टः। अतः तृणमिव तां वने परित्यक्तवान्। तदर्थं शोकमपि न कृतवान्। परन्तु अद्य चिरपरिचिताः ते पदार्थाः मां परिद्रवयन्ति। अतः अशरणोऽहं रोदिमि। किं सन्तुष्टाः यूयम्? देवा, अतिक्रान्ते विषये धैर्यम् अवलम्ब्यताम्। किं वदसि? धैर्यमिति?
देव्या विरहितस्य मम 12 वर्षमेतत्। एतावता सीतायाः नामापि नष्टमिव, तथापि न गताः रामस्य प्राणाः। किमन्यत् धैर्यं भवेत्? देवी जानकी। मोहितास्मि आर्यपुत्रस्य एतैर्व वचनैः। अपि खलु मया यथा तिरश्चीन मलातशल्यं प्रत्युक्तमन्तः सविशश्च दंशः, तथैव तीव्रो हृदि शोकशङ्कुः मर्माणि गृह्णन्नपि किं न सोढः। एवमस्मि मन्दभागिनी पुनः पुनरायासकारिणी आर्यपुत्रस्य। अहो अद्यापन्नो देवः, तदस्य अवधानम् अन्यत्र आकर्षामि। देवा, चिरपरिचितान् एतान् जनस्थानप्रदेशान् पश्याव। एवमस्तु। अहो सन्दीपनोपायेव दुःखस्य प्रियसखी विनोदनोपाय इति मन्ये। अस्मिन्नेव लतागृहे त्वमभव तन्मार्गदत्ते क्षणः, साहंसैः कृतकौतुका चिरमभूत् गोदावरी सैकते। आयान्त्या परिदुर्मनायितमिव त्वां वीक्ष्य बद्धस्तया, कातर्यादरविन्द कुड्मलनिभो मुग्धः प्रणामाञ्जलिः। दारुणासि वासन्ति दारुणासि, या एतैः मर्मोद्घाटनैः वचनैः पुनः पुनः मां मन्दभागिनीम् आर्यपुत्रं च विह्वलयसि। अयि चण्डि जानकी, इतस्ततः दृश्यसे इव, परन्तु दर्शनेन तु नानुगृह्णासि। हा देवी स्फुटति हृदयं ध्वंसते देहबन्ध, शून्यं मन्ये जगत् अविरतज्वालम् अन्तर्ज्वलामि। सीदन्नन्धे तमसि विधुर मज्जतीवान्तरात्मा, विश्वं मोहस्थगयति कथम्। मन्दभाग्यः करोमि। हाधिक्! पुनरपि मूर्छितः आर्यपुत्रः। देवा, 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 समाश्वसिः, समाश्वसिः। आर्यपुत्र, मां मन्दभागिनीमुद्दिश्य सकल जीवलोकाधारस्य भवतः एवं वारं वारं दशापरिणाम इति आहतास्मि। समाश्वसिः वत्से, समाश्वसिः। पुनस्तव पाणिस्पर्श एव रामभद्रस्य जीवनोपायः। कष्टम् अद्यापि नोच्वसिति। हा प्रिय सखी सीते, क्वासि संभावय आत्मनो जीवितेश्वरम्।
ಆರ್ಯಪುತ್ರ दिष्ट्या प्रत्यापन्न चेतनो रामभद्रः। अहो शरीरस्य अंगानि अमृतलेपेन कापि आलिम्पति वा अनुभवामि। अयं च स्पर्शः मां पुनरपि जीवयति, परन्तु आनन्दातिरेकात् मोहमपि जनयतीव। सखी वासन्ती, दिष्ट्या वर्धसे। कथमिव? सखी किमन्यत्? पुनरपि प्राप्ता जानकी। अयि देव, रामभद्र कुत्र सा? पश्य, नन्वियं पुरत एव। अयि देव, मर्मच्छेद दारुणैः एतैः प्रलापैः सखी विपत्ति दुःखदग्धामपि मंदभागिनी मां पुनरपि किमिति दहसि? अपसर्तुम् इच्छामि। स्वभावसौम्यशीतलेन आर्यपुत्रस्पर्शेन अवशैव संवृत्तः मे हस्तः। सखी, कुतः प्रलापः? गृहीतो यः पूर्वं परिणयविधौ कङ्कणधरः, चिरं स्वेच्छास्पर्शैः अमृतशिशिरैर्यः परिचितः, स एवायं तस्याः तदितरकरौपम्यसुभगः, मया लब्धः पाणिः ललितकदलीकन्दलनिभः। अधिक आर्यपुत्र स्पर्श मोहितायाः प्रमादः खलु संवृत्तः। सखी वासन्ती, आनन्दातिरेकेण परवान् अस्मि। तत्त्वमपि धारय। कष्टम्, उन्माद एव। हाधिक् प्रमादः। सीतायाः कम्पमानः स्वेदपूर्णश्च करपल्लवः मम कम्पमानात् हस्तात् सहसैव परिभ्रष्टः। हा सीते, कुत्रासि? कुत्रासि सीते? अहो, अद्यापि न शक्नोमि आत्मानं पर्यवस्थापयितुम्। अहो प्रियस्पर्शसुखेन वत्सा अधुना मेघजलेन सिक्ता स्फुटकोरका कदम्बयष्टिरिव संवृत्ता। लज्जितास्मि भगवत्याः तमसायाः अनेन वचनेन। कथं नास्त्येव? अयि निष्करुणे, निष्करुणे वैदेहि। आम्, निष्करुणैवाहम्। या एतदवस्थां गतं त्वां दृष्ट्वापि जीवामि। क्वासि प्रिये? देवी, प्रसीद प्रसीद। मामेवं विधं परित्यक्तुं नार्हसि। आर्यपुत्र, विपरीतमेतत्। नाहं त्वां परित्यक्तवती, त्वमेव मां परित्यक्तवानसि। देव, समाश्वसिः। स्वेनैव लोकोत्तरेण धैर्येण आत्मानं संस्तम्भय। कुत्र मे प्रियसखी? व्यक्तं नास्त्येव। कथमन्यथा वासन्ती अपि न पश्येत्? अपि खलु स्वप्न एष स्यात्। न चास्मि सुप्तः। कुतो रामस्य निद्रा? सर्वथा चित्तविभ्रम एषः। मयैव दारुणया
विप्रलब्धः आर्यपुत्रः। देवा, अत्र पश्य। अत्रैव रावणस्य रथं जटायुः भग्नं कृतवान्। रावणोऽपि अत्र एव सीतां गृहीत्वा आकाशम् उत्पतितवान्। आर्यपुत्र, अयं दुरात्मा तातं जटायुषं मारयति, माम् अपहरति। परित्रायस्व, परित्रायस्व। आह पाप! जटायु प्राणापहारक, सीतापहारिन्, लंकापते रावण, कुत्र गच्छसि? देवा, किम् अद्यापि कुप्यति तस्मै राक्षसाय? तदानीन्तनः सीतावियोगस्तु रावणवधावधिकः आसीत्। हन्त अयं तु निरवधिः। निरवधिरिति हा हतास्मि मन्दभागिनी। हा कष्टम्! व्यर्थं यत्र कपीन्द्रसख्यमपि मे वीर्यं हरिणां वृथा प्रज्ञा जाम्बवतो न यत्र न गतिः पुत्रस्य वायोरपि मार्गं यत्र न विश्वकर्मतनयः कर्तुं नलोऽपि क्षमः सौमित्रेरपि पत्रिणामविषये तत्र प्रिये क्वासि मे तत्र प्रिये क्वासि मे। बहुमानितास्मि तं तव विरहम्। सखी वासन्ती, दुःखायैव इदानीं रामस्य सुहृदां दर्शनम्। कियच्चिरं त्वां रोदयिष्यामि, तदनुजानीहि मां गमनाय। भगवती तमसे, गच्छति इदानीम् आर्यपुत्रः। वत्से, समाश्वसिः समाश्वसिः। आवामपि कुशलवयोः वर्षवर्धनमङ्गलं सम्पादयितुं भागीरथी समीपमेव गच्छावः। भगवती प्रसीद, क्षणमपि तावत् दुर्लभदर्शनं पश्यामि। सः धर्मचारिण्या सह अश्वमेधः अनुष्ठेयः अस्ति। सह धर्मचारिणी आर्यपुत्र, का सा? परिणीतमपि किम्? नहि नहि, हिरण्मयी सीता प्रतिकृतिः। आर्यपुत्र, इदानीमसि त्वम्। अहो, अधुना मम परित्यागलज्जाशल्यम् उन्मूलितम् आर्यपुत्रेण। तत्रापि तावत् बाष्पदिग्धं चक्षुः विनोदयामि। धन्या खलु सा, या एवम् आर्यपुत्रेण मान्यते। अयि वत्से, त्वमेव खलु सा। परिहसितास्मि भगवत्या। अहो, गमनं प्रति कार्यहानिः यतः न भवति तथा कार्यम्। तथास्तु। हाधिक् प्रतिकूला इदानीं मे संवृत्ता वासन्ति। वत्से, ये हि गच्छावः। एवं करिष्यावः। हन्त, कथं गच्छसि त्वं? ते चक्षुः अत्रैव प्रत्युक्तमिव। विमानराजा, इतः
नमः सुकृतपुण्यजनदर्शनीयाभ्याम् आर्यपुत्रचरणकमलाभ्याम्। कियच्चिरं वा मेघान्तरेण पूर्णचन्द्रस्य दर्शनम्। अहो संविधानकम्। एको रसः करुणयेव निमित्तभेदात् भिन्नः पृथक् पृथगिव श्रयते विवर्ता